ओम उशन्तस्त्वाहवामः आनो अग्नेषु केतुना त्वं सोम महे भगं त्वं सोम प्रचिकितो मनीषा त्वजाहिनः पितरः सोम पूर्वे त्वं सोम पितृभिः संविदानः बरेशतः पितराहं पितॄन् उपऊताः पितरोऽग्निस्वात्ताः पितरः अग्निस्वात्तान् ऋतुमतो हवामहे नराशकुं से सोमपीठं य आशुः तेनो अर्वन्तः स्वहवा भवन्तु सन्नो भवन्तु द्विपदे सञ्चतुष्पदे ये अग्निस्वात्ता येनग्निस्वात्ताः अगं होम च पितरः सोम्यासः परे वरे मृतासो भवन्तः अधिब्रवन्तु ते अवन्तस्मान् वान्याये दुग्धे जुषमानाः करम्भम् उदीरान्ना अवरे परे च अग्निस्वात्ता ऋतुभिः संविदानाः इंद्रवन्तो हविरिदञ्जुषन्तां यदग्ने कव्यवाहनत्वमग्न ईडितो जातवेदः मातली कव्यैः एता त्रिपुर्देवत्रा जेहमानाः होत्रावृधा स्तोमतष्टासो अर्कैः आग्नेया हि सुविदत्रेभिरर्वाङ् सत्यैः कव्यैः पितृभिर्घर्मसद्भिः हव्यवाहमजरं पुरुप्रियम् अग्निं घृतेन हविषा सपर्यन् उपासदं कव्यवाहं पितॄणां स नः प्रजां वीरवती गुं समृण्वतु। ओम अयं वावयः पवते सोऽग्निन्नाचिकेतः स यत्प्राङ् प्रवते तदा शशिरः अथ यद्दक्षिणा स दक्षिणः पक्षः अथ यत्प्रत्यको तत्पुच्छं यदुदङ् स उत्तरः पक्षः अथ यत्संवाति ततश्च समञ्चनं च प्रसारणं च अथो सम्पदेवाश्च सकुं हवास्मे स कामः पद्यते यत्कामो यजते यो अग्निन्नाचिकेतं चिनुते यवचेनमेवं वेद यो हवाग्नेन्नाचिकेतस्यायतनं प्रतिष्ठां वेद आयतनवान् भवति गच्छति प्रतिष्ठां हिरण्यं वा अग्नेन्नाचिकेतस्यायतनं प्रतिष्ठा य एवं वेद आयतनवान् भवति गच्छति प्रतिष्ठां यो हवाग्नेन्नाचिकेतस्य शरीरं वेद स शरीर एव स्वर्गं लोकमेति हिरण्यं वा अग्नेन्नाचिकेतस्य शरीरं य एवं वेद स शरीर एव स्वर्गं लोकमेति अथो यथा रुक्म उत्तप्तो भायात् एवमेव स तेजसा यजसा अस्मिग्गुश्च लोके मुष्मिग्गुश्च भाति वरवो हवैनामैते लोकाः ये वरेनादित्यम् अथ हैते वरीयागंसो लोकाः ये परेनादित्यम् अन्तवन्तकं हवा ये सक्षय्यं लोकं जयति यो वरेनादित्यम् अथ हैषोऽनन्तमपारमक्षय्यं लोकं जयति यः परेनादित्यम् अनन्तकं हवा अपारमक्षय्यं लोकं जयति यो अग्निन्नाचिकेतं चिनुते यवुचेनमेवं वेद अथो यथा रथे तिष्ठं प्रक्षसी पर्यावर्तमाने प्रत्यपेक्षते एवमहोरात्रे प्रत्यपेक्षते नास्याहोरात्रे लोकमाप्नुतः यो अग्निन्नाचिकेतं चिनुते यवुचेनमेवं वेद।